श्री परमात्मने नमः। यथार्थ गीता श्रीमद्भगवद्गीता अथ पंचदशोऽध्यायः। महापुरुषाः संसारममुं विभिन्नैः दृष्टान्तैः प्रबोधयितुं प्रयासम् अकुर्वन्। केनचिन् महापुरुषेण भवाटवी कथितोऽयं संसारः, तर्हि केनचित् संसारः सागर इति कथितः। अवस्थाभेदेनेनं भवनदी भवकूपश्च कथितौ केनचित्। कदाचिच्च अस्य गोपदेन तुलना कृता। केनचिदर्थात् यावान् इन्द्रियाणां विस्तारोऽस्ति तावानेव संसारः, अन्तेऽपि समायातावस्था यत् नामलेत भव सिन्धु सुखाहि, अर्थात् नामग्रहणानन्तरं भवसिन्धुरपि शुष्को जातः इति। संसारे किं पूर्वोक्ताः समुद्राः सन्ति। योगेश्वरः श्रीकृष्णः अपि संसारं समुद्रस्य वृक्षस्य च संज्ञां दत्तवान्। 12 तेनोक्तं ये सन्ति मम अनन्याः भक्ताः तेषां संसारसमुद्रादुद्धारः क्रियते मया। अत्र प्रस्तुताध्याये योगेश्वरः श्रीकृष्णः वदति यत् संसारः एको वृक्षोऽस्ति। एनं छिन्दन् एव योग्यजनः तत्परं पदं मार्गते। पश्यतु श्रीभगवानुवाच। ऊर्ध्वमूलमधः शाखम् अश्वत्थं प्राहुरव्ययम् छन्दांसि यस्य पर्णानि यस्तं वेद स वेदवित्। अर्जुन, ऊर्ध्वमूलं नाम उपरि भागे परमात्मैव यस्यास्ति मूलम्, अधःशाखं नाम नीचैः प्रकृतिरेव यस्य शाखाः सन्ति। एतादृशं संसाररूपिणं पिप्पलस्य वृक्षम् अविनाशिनं कथयन्ति। वृक्षस्तु अश्वः अर्थात् आगामी दिनं यावदपि न स्थातुमर्हः। यदा भवदेच्छा तं छिन्देत् किन्तु अविनाशी। श्रीकृष्णानुसारेण 2 अविनाशिनौ वर्तेते। एकः अविनाशी संसाररूपी वृक्षोऽस्ति, अपरस्तु ततः परः परमाविनाशी सनातनः अस्ति। वेदाः अस्य अविनाशिनः संसारपादपस्य पत्राणि कथितानि सन्ति। यो पुरुषः इमं संसाररूपिणं वृक्षं पश्यन् विदितं करोति सः वेदज्ञो मन्यते। यस्तं संसारवृक्षं ज्ञातवान् स वेदमपि ज्ञातवान्, न तु ग्रन्थाध्येता। पुस्तकाध्ययनेन तु तदभिमुखम् अग्रे सर्तुं प्रेरणामात्रं मिलति। संसारवृक्षस्य पत्राणां स्थानोपरि वेदानां का आवश्यकता। यथार्थतः पुरुषः अटन् भ्रमन् यम् अन्तिमं किसलयवृन्तम् अर्थात् अन्तिमं जन्म गृह्णाति तत एव वेदानां तानि छन्दांसि कल्याणस्य सर्जनं कुर्वन्ति। तत एव प्रेरणां यच्छन्ति, तत एव तेषाम् अस्ति उपयोगः, तत एव भ्रमः समाप्यते। सस्वरूपोन्मुखं घूर्णयति तथा अधश्चोर्ध्वं प्रसृतास्तस्य शाखा गुणप्रवृद्धा विषयप्रवालाः अधश्च मूलान्यनुसन्ततानि
कर्मानुबन्धीनि मनुष्यलोके। तत्संसारवृक्षस्य त्रिभिः गुणैः संवर्धिता विषयभोगरूपनूतनपल्लवान्विताः शाखाः नीचैः उच्चैः सर्वत्र प्रसृताः सन्ति। नीचैरभिमुखं कीटपतङ्गं यावत् उच्चैस्तु देवभावमादाय ब्रह्मपर्यन्तं विस्तृता वर्तन्ते। तथा मनुष्ययोनिः एव कर्मानुसारतः बन्धनकारिकाः सन्ति। अपराः सर्वाः योनयः केवलं भोगाय सन्ति। मनुष्ययोनिः एव कर्मानुसारेण बन्धनं सूते। न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा। अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा। किन्तु अस्य संसारवृक्षस्य यादृशं स्वरूपं वर्णितं न तादृशम् इह क्वचित् लभ्यते। कुतो हि नास्ति आदिः न अन्तः, तथा सम्यक् प्रकारेण अस्य स्थितिः अपि न सुलभा। कुतो हि अयमस्ति परिवर्तनशीलः। इमं सुदृढमूलं वृक्षं दृढेन असङ्गशस्त्रेण अर्थात् वैराग्यरूपिणा शस्त्रेण छेदयित्वा अर्थात् संसाररूपवृक्षस्य कर्तनम् आवश्यकम्। नैवं यत् पिप्पलस्य मूले परमात्मवासः तथा पिप्पलस्य पत्राणि वेदाः सन्ति। एवं मन्यमानः पिप्पलस्य आर्तिक्यं कर्तुमारेभिरे। अस्य संसारवृक्षस्य मूलं तु स्वयं परमात्मैव बीजरूपेण प्रसृतो विद्यते। किमसौ परमात्मापि छेत्स्यते? दृढवैराग्यद्वारेण अस्याः प्रकृतेः सम्बन्धविच्छेदो जायते। एतदेव कृन्तनम्। कर्तृत्वा किं विधेयम्? ततः पदं तत्परिमार्गितव्यम् यस्मिन् गता न निवर्तन्ति भूयः। तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्तिः प्रसृता पुराणी। दृढवैराग्यद्वारेण संसारवृक्षस्य कृन्तनानन्तरं तस्य परमपदपरमेश्वरस्य सम्यग् रूपेण अन्वेषणं कर्तव्यम्। यस्मिन् सम्प्राप्ताः पुरुषाः पुनः संसारे न हि समायान्ति, अर्थात् पूर्णनिवृत्तिं प्राप्तं कुर्वन्ति। किन्तु तस्य परमात्मनः अन्वेषणं केन प्रकारेण सम्भवमस्ति? योगेश्वरः कथयति, एतदर्थं समर्पणं परमम् आवश्यकमस्ति। यस्मात् परमेश्वरात् प्राचीनतमस्य संसारवृक्षस्य प्रवृत्तिः विस्तारः अभवत्। तस्य आदिपुरुषस्य परमात्मनः शरणागतोऽस्म्यहम्, अर्थात् तस्य शरणगमनं विना वृक्षः न छेत्स्यति। इदानीं शरणागतः वैराग्ये संस्थितः पुरुषः कथं जानीयात् यत् वृक्षकर्तितः? तस्य परिचितिः किमस्ति? अतोपरि कथयति कृष्णः। निर्मानमोहाजितसङ्गदोषा अध्यात्मनित्या विनिवृत्तकामाः द्वन्द्वैर्विमुक्ताः सुखदुःखसंज्ञैर्
गच्छन्त्यमूढाः पदमव्ययम् तत्। उपर्युक्त प्रकारेण समर्पणेन यस्य मोहमानौ नष्टौ अभवताम् आसक्तिरूपः संगदोषः येन जितः अध्यात्मनित्या अर्थात् परमात्मनः स्वरूपे यस्य निरन्तरं स्थितिः वर्तते, यस्य कामनाः विशेषरूपेण निवृत्ताः अभवन्, सुख-दुःख-द्वन्द्वयोर्विमुक्तः ज्ञानी जनः तद् अविनाशिनं परमपदं लभते। यावद् इयम् अवस्था नायाति तावत् संसारवृक्षः न छिद्यते। इयत् यावत् वैराग्यस्य आवश्यकता भवति तस्य परमपदस्य स्वरूपं किमस्ति यं प्राप्नुवन्ति साधकाः। न तद्भासयते सूर्यो न शशाङ्को न पावकः यद्गत्वा न निवर्तन्ते तद्धाम परमं मम। तत्परमपदं न सूर्यः न च चन्द्रमाः तथा नाग्निः प्रकाशयति। यत्परमपदं सम्प्राप्य मनुष्यः पूर्वोक्तसंसारे न प्रविशति एतदेव मदीयं परमधाम अस्ति। अर्थात् तस्य पुनर्जन्म न भवति। अस्य परमपदस्य प्राप्तौ सर्वेषां समानोऽधिकारोऽस्ति। अतोपरि कथयति कृष्णः, ममैवांशो जीवलोके जीवभूतः सनातनः मनः षष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। जीवलोके अर्थात् अस्मिन् देहे अर्थात् शरीरमेव लोकः अस्ति। अत्र अयं जीवात्मा ममैव सनातनः अंशः अस्ति। स च उक्तत्रिगुणमयमायायां स्थितानि मनसा सहितानि पञ्चेन्द्रियाणि आकर्षति। कथमित्थम्? शरीरं यदवाप्नोति यच्चाप्युत्क्रामतीश्वरः गृहीत्वैतानि संयाति वायुर्गन्धानि वाशयात्। येन प्रकारेण वायुः गन्धस्थानतः गन्धं गृहीत्वा प्रवहति तथैव देहस्य स्वामी जीवात्मा यत् पूर्वशरीरं त्यजति ततः मनसा सहित पञ्च ज्ञानेन्द्रियस्य कार्यकलापं गृहीत्वा नाम आकर्षणं कृत्वा सहैव नीत्वा पुनर्यत् शरीरं प्राप्तं भवति तस्मिन् प्रविशति। अर्थात् यदा अग्रिमं शरीरं तत्कालं मिलति इति सुनिश्चितमस्ति तर्हि पिष्टान्नस्य पिण्डं विरच्य कस्मै प्रदीयते, कः गृह्णाति? अत एव श्रीकृष्णः अर्जुनमुक्तवान् आसीत्, यद् इदम् अज्ञानं त्वयि कुतः प्रादुर्भूतम्, यत् पिण्डोदकक्रिया लुप्ता भविष्यति इति। तत्र गत्वा किं करोति? मनसा सहितानि कानि षडिन्द्रियाणि? श्रोत्रं चक्षुः स्पर्शनं च रसनं घ्राणमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते। तस्मिन् शरीरे प्रविष्टो भूत्वा अयं जीवात्मा कर्णाभ्यां नयनाभ्यां त्वचा जिह्वया नासिकया मनसा च संयुतो अर्थात् एतेषां योगेन विषयाणां सेवनं करोति।
किन्तु एवं न दृष्टिगोचरायते, सर्वे तं द्रष्टुं न सक्षमाः। अत उपरि कथयति श्रीकृष्णः। उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणान्वितं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषः। शरीरं विहाय गच्छन्तं, शरीरे स्थितं, विषयान् भुञ्जन्तं अथवा त्रिगुणयुतं जीवात्मानं विशेषमूढाः अज्ञानिनः च न जानते। केवलं ज्ञानरूपी नेत्रयुताः एव तं बुध्यन्ते, पश्यन्ति। साधु एवमेवास्ति इति तेषां ज्ञानम्। इदानीं सा दृष्टिः कथं लभेत? अग्रे पश्यतु। यतन्तो योगिनश्चैनं पश्यन्त्यात्मन्यवस्थितं यतन्तोऽप्यकृतात्मानो नैनं पश्यन्त्यचेतसः। योगिजनाः स्वहृदये चित्तं सर्वतः समाकृष्य एनम् आत्मानं यत्नेन प्रत्यक्षं निरीक्षन्ते। किन्तु अकृतार्थात्मयुक्ताः अर्थात् मलिनान्तःकरणवन्तः मूढजनाः यत्नं कुर्वाणः अपि इमं न विन्दन्ति। कुतो हि तेषाम् अन्तःकरणं बाह्यप्रवृत्तिषु सम्प्रति विकीर्णमस्ति। चित्तं सर्वतः समाकृष्य अन्तरात्मनि प्रयत्नशीलाः भावुकजनाः एव तं प्राप्तुम् अर्हाः भवन्ति। अतः अन्तःकरणेन स्मरणं सततं भवत्यावश्यकम्। इदानीं तेषां महापुरुषाणां स्वरूपे याः विभूतयः मिलन्ति, यत्पूर्वञ्च वर्णितं तदुपरि प्रकाशं वितनोति। यदादित्यगतं तेजो जगद्भासयतेऽखिलं यच्चन्द्रमसि यच्चाग्नौ तत्तेजो विद्धि मामकम्। यत्तेजः सूर्ये संस्थितं सत् सम्पूर्णं जगत् प्रकाशयति, यत्तेजः चन्द्रमसि विद्यमानं विद्यते, यत्तेजः च अग्नौ दीप्यते, एतत् तेजः पुञ्जं त्वं ममेव विद्धि। साम्प्रतं तेन महात्मना विधीयमानं कार्यं वर्णयति। गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधीः सर्वाः सोमो भूत्वा रसात्मकः। अहमेव पृथिव्यां प्रविश्य स्वशक्त्या निखिलभूतमण्डलं दधामि। चन्द्रमसि च रसस्वरूपो भूत्वा सम्पूर्णं वनस्पतिसमूहं पुष्णामि। अहं वैश्वानरो भूत्वा प्राणिनां देहमाश्रितः प्राणापानसमायुक्तः पचाम्यन्नं चतुर्विधम्। अहमेव प्राणिनां शरीरे जठराग्निरूपेण स्थित्वा प्राणापानाभ्यां युक्तः
चतुष्टयप्रकारकमन्नं पचामि। चतुर्थाध्याये स्वयं योगेश्वरेण श्रीकृष्णेन इन्द्रियाग्निः, संयमाग्निः, योगाग्निः, प्राणापानाग्निः, ब्रह्माग्निः इत्यादि 13-14 अग्नीनाम् उल्लेखः कृतः। येषु सर्वेषां परिणामः ज्ञानमस्ति। ज्ञानमेव अग्निः अस्ति कथयति श्रीकृष्णः। एवम् अग्निस्वरूपो भूत्वा प्राणापानाभ्यां युक्तः 4 विधिभिः अर्थात् जपः सदैव श्वासप्रश्वासाभ्यां भवति। तस्य जपस्य 4 सन्ति विधयः: वैखरी, मध्यमा, पश्यन्ति, पराश्च। एभिः 4 विधिभिः समुत्पन्नम् अन्नम् अहमेव पाचयामि। श्रीकृष्णमतानुसारेण ब्रह्मैवैकमात्रमन्नमस्ति येनात्मा पूर्णरूपेण तृप्यते, पुनः कदापि न भवति अतृप्तः। शरीरस्य पोषकप्रचलितानि अन्नानि तेभ्यः योगेश्वरः आहारस्य संज्ञां दत्तवान्, युक्ताहारादिः इति। वास्तविकम् अन्नं परमात्मास्ति। वैखरी, मध्यमा, पश्यन्ति, परायाश्च 4 विधिभिः निःसृत्यैव तदन्नं परिपक्वं भवति। एतदेव अनेके महापुरुषाः नामरूपलीलाधामेति कथितवन्तः। पूर्वं नाम्नः जपः भवति, क्रमशः हृदयदेशे इष्टस्य स्वरूपं प्रकटयितुं प्रारभते। तत्पश्चात् इष्टस्य लीलायाः बोधः भवितुं लगति यत् सः ईश्वरः केन प्रकारेण प्रतिकणं व्याप्तः अस्ति, केन प्रकारेण स सर्वत्र कार्यं करोति। अनेन प्रकारेण हृदयदेशे क्रियाकलापानां दर्शनमेव लीलास्ति। अर्थात् बहिर्क्षेत्रे रामलीला रासलीलावत् लीला नहि, तस्य ईश्वरीयलीलायाश्च प्रत्यक्षम् अनुभूतिं कुर्वन् यदा मूललीलाधारिणः जायते संस्पर्शः तदा धाम्नः स्थितिः समायाति। तां ज्ञात्वा साधकः तस्यामेव प्रतिष्ठितः भवति। तस्यां प्रतिष्ठापनं परावाण्याश्च परिपक्वावस्थायां परब्रह्मणः स्पर्शं कृत्वा तत्र सुस्थिरीभवनम् उभौ सहैव भवतः। अनेन प्रकारेण प्राणापानयोः अर्थात् श्वासप्रश्वासाभ्यां युक्तो भूत्वा 4 विधिभिः अर्थात् वैखरी, मध्यमा, पश्यन्ति तथा परायाश्च क्रमशः जाते उत्थाने परायाः पूर्तिकाले तदन्नं ब्रह्म परिपक्वं भवति। मिलत्यपि पचत्यपि पात्राण्यपि परिपक्वानि भवन्ति। सर्वस्य चाहं हृदि सन्निविष्टो मत्तः स्मृतिर्ज्ञानमपोहनञ्च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेम चाहम्। अहमेव सर्वेषां प्राणिनां हृदये अंतर्यामी स्वरूपेण स्थितोऽस्मि। मम द्वारैव स्वरूपस्य स्मृतिः अर्थात् सुरतिः या तत्त्वभूतं परमात्मानं विस्मारयति तस्य स्मरणं जागरणं भवति। प्राप्तिकालस्य चित्रणमिदम्। स्मृत्या सहैव ज्ञानम् अर्थात् साक्षात्कारः, अपोहनञ्च अर्थात् बाधानां शमनं ममेष्टस्वरूपेणैव भवति। सर्ववेदैः वेदितव्योऽस्मि।
वेदान्तस्य कर्ता अर्थात् वेदस्य अन्तः स वेदान्तः अर्थात् पृथगासीत् तदैवाभवद्बोधः। यदा जानन् सन्नेव तस्मिन् स्वरूपे प्रतिष्ठितो जातः तदा कः कं विजानीयात्? वेदस्य अन्तिमायाः स्थितेः कर्ता अहमेवास्मि, वेदविच्चापि अहमेवास्मि अर्थात् अहं वेदज्ञः। अध्यायस्य आरम्भे तेनोक्तं यत् संसारः वृक्षः अस्ति, उपरि परमात्मनः मूलम्, अधश्च प्रकृतिपर्यन्तशाखाः सन्ति। यः पुरुषः अस्मात् मूलात् प्रकृतेः विभाजनं कृत्वा जानाति स मूलतो जानाति, स वेदविदस्ति। अत्र कथयति कृष्णः यदहं वेदविदस्मि। तं यः जानाति श्रीकृष्णः आत्मानं तेषां तुलनायां समस्थापयत्। कुतो हि स वेदविद् अहमपि वेदविद्, तदा तुलना समीचीना। श्रीकृष्णः एकः तत्त्वज्ञः महापुरुषः, योगिनामपि आसीत् परमयोगी। अत्र प्रश्नः जातः समाहितः। अथ कथयति यत् संसारे पुरुषस्य रूपद्वयमस्ति। द्वाविमौ पुरुषौ लोके क्षरश्चाक्षर एव च, क्षरः सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। अर्जुन, अस्मिन् संसारे क्षरम् अर्थात् क्षयशीलाः परिवर्तनशीलाः, अक्षरम् अर्थात् अक्षयाः इत्थं परिवर्तनशीलाः अपरिवर्तनशीलाश्च द्विधाः पुरुषाः वर्तन्ते। तेषु सम्पूर्णभूतप्राणिनां शरीरं क्षरं नाशवच्च अस्ति, क्षरपुरुषः अस्ति। अद्य तु अस्तित्वं श्वः नास्ति। अयं कूटस्थपुरुषः अविनाशी कथ्यते। साधनेन मनसा सहितेन्द्रियस्य निरोधः अर्थात् यस्य इन्द्रियसमूहकूटस्थः अस्ति स एव अक्षरः उच्यते। किन्तु अयमपि पुरुषस्य अवस्थाविशेषः एव अस्ति। यदि शरीरं शरीरजन्मकारणात् संसारक्रमश्चलति तदा भवान् क्षरपुरुषः अस्ति। उभाभ्यां भिन्नोऽपि एकः अन्यः पुरुषोऽप्यस्ति। उत्तमः पुरुषस्त्वन्यः परमात्मेत्युदाहृतः, यो लोकत्रयमाविश्य बिभर्त्यव्यय ईश्वरः। तयोः क्षराक्षरयोः द्वयोः अत्युत्तमः पुरुषः तु अन्यः एव अस्ति, यस्त्रिषु लोकेषु सम्प्रविश्य सर्वस्य धारणं पोषणं च करोति। अविनाशी परमात्मा च ईश्वरः एवं वर्णितः अस्ति। परमात्मा अव्यक्तः अविनाशी पुरुषोत्तमः इत्यादयः तस्य परिचायकाः शब्दाः सन्ति। वस्तुतः अयम् अन्यैवास्ति अर्थात् अनिर्वचनीयोऽस्ति। अयं क्षराक्षरयोः परे परामहापुरुषस्य अन्तिमावस्थास्ति, यत् परमात्मेत्यादिभिः शब्दैः सङ्केतितः। कुतो विद्यते? किन्तु तदन्यः अर्थात् अनिर्वचनीयः वर्तते। तस्यां स्थितावेव योगेश्वरः श्रीकृष्णः निजपरिचयं ददाति।
यथा यस्मात्क्षरमतीतोऽहम् अक्षरादपि चोत्तमः अतोऽस्मि लोके वेदे च प्रथितः पुरुषोत्तमः। अहम उपर्युक्त नाशवतः परिवर्तनशील क्षेत्रतः सर्वथा अतीतोऽस्मि। अक्षरात् अविनाशिनः कूटस्थात् पुरुषात् च अहम् उत्तमोऽस्मि। अतएव लोके वेदे च अहम् पुरुषोत्तम इति नाम्ना विख्यातोऽस्मि। यो मामेवमसम्मूढो जानाति पुरुषोत्तमम् स सर्वविद् भजति माम् सर्वभावेन भारत। भारत, यथा पूर्वं सविस्तारं वर्णितं यदेवं प्रकारेण ज्ञानी पुरुषः पुरुषोत्तमं मां साक्षात् जानाति। अयं सर्वज्ञः पुरुषः सर्वप्रकारेण मां परमात्मानम् एव भजति। स मत्तः नास्ति पृथक्। इति गुह्यतमं शास्त्रम् इदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृत्यश्च भारत। निष्पाप अर्जुन, अनेन प्रकारेण इदम् अतिगोपनीयं शास्त्रं मया विवेचितम्। इदं तत्त्वेन ज्ञात्वा मनुष्यः पूर्णज्ञः कृतार्थश्च भवति। अतः योगेश्वर श्रीकृष्णस्य इयं वाणी स्वस्यां पूर्णं शास्त्रमस्ति। श्रीकृष्णस्य इदं रहस्यम् अतीव गोपनीयमासीत्। स केवलम् अनुरागीवर्गं प्रत्युक्तवान्। इदं रहस्यम् अधिकारिणां कृते आसीत्, न सर्वेभ्यः। किन्तु इदं रहस्यं शास्त्रोल्लेखे समायाति। सर्वेषां पुरतः पुस्तकं भवति, अत एव लगति श्रीकृष्णः सर्वान् प्रति उक्तवान्। किन्तु वस्तुतः इदम् अधिकारिभ्यः एव अस्ति। श्रीकृष्णस्य इदं स्वरूपं सर्वेभ्यः नासीत्। कश्चित् कृष्णं राजारूपेण, कश्चित् दूतरूपेण, कश्चित् यादवरूपेण मन्यते स्म। किन्तु अधिकारिणम् अर्जुनं प्रति नासौ किमपि तिरोधानं कृतवान्। अर्जुनोऽपि ज्ञातवान् यदयं परमपुरुषः पुरुषोत्तमः कृते सति गोपने तस्य कल्याणं न भवितुं शक्यम्। इयमेव विशेषता परमात्मपदं प्राप्तस्य प्रत्येकं महापुरुषस्य अन्तराले प्राप्ता दृश्यते। रामकृष्ण परमहंसदेवः एकदा बहु प्रसन्नासीत्। भक्ताः पपृच्छुः, अद्य तु भवान् अतिप्रमोदितोऽस्ति। सोऽब्रवीत्, अद्याहं सपरमहंसो जातः। तस्य समकालीनः कश्चित् आसीत् महापुरुषः परमहंसः। तं प्रति सङ्केतम् अकरोत्। किञ्चित् कालानन्तरं स मनसा कर्मणा वचसा च विरक्तिं सम्पोष्य स्वानुयायिनः भक्तान् अगादीत्, पश्यत, इदानीं यूयं सन्देहं न कुरुत। अहं स एव रामोऽस्मि, यः त्रेतायाम् अभवत्। स एव कृष्णोऽस्मि, यः द्वापारे आसीत्। अहं तस्यैव पवित्रात्मास्मि, तदेव स्वरूपोऽस्मि। यदि प्राप्तिः लक्ष्यमस्ति तर्हि मां पश्यत।
साधु अनेन प्रकारेण पूज्य गुरु महाराजाः अपि कथयन्ति स्म, हो अहमपि भगवतः दूतोऽस्मि। ये सच्चामुचं साधवः सन्ति ते परमात्मनः दूताः कथ्यन्ते। मम द्वारैव परमात्मनः सन्देशो मिलति। ईसा मसीहेनोक्तम्, अहं भगवतः पुत्रोऽस्मि, ममान्तिकम् आगच्छत। एतदर्थं यत् यूयम् ईश्वरस्य पुत्राः कथयध्वम्। अतः सर्वे ईश्वरस्य पुत्राः भवितुं शक्नुवन्ति। आम्, इदं तथ्यं पृथगस्ति यत् अन्तिकागमनस्य तात्पर्यं तत्प्राप्तिसाधना साधनक्रमे अग्रेसरः भवन् सन् तत्पूरणीयम्। मुहम्मद साहबेनोक्तम्, अहम् अल्लाहस्य रसूलोऽस्मि, सन्देशवाहकोऽस्मि। पूज्य महाराजाः सर्वान् एतद् उपदिशन्ति स्म। न कस्यापि विचारस्य खण्डनं न च मण्डनं, किन्तु ये वैराग्यसाधनायां सपरिकरस्तत्पराः आसन् तान् कथयन्ति स्म, केवलं मम स्वरूपम् अवलोकयत। यदि तस्य परमतत्त्वस्य कामनास्ति तदा मां पश्यत। सन्देहं मा कुरुत। बहुभिः सन्देहः कृतः, तर्हि अनुभवेत् तान् प्रकाश्य कठोरशब्दप्रयोगं कृत्वा तान् बाह्यविचारेभ्यः परिवर्त्य यस्मिन् योगेश्वरः नाम श्रीकृष्णस्यानुसारेण यत् द्वितीयाध्याये 40 श्लोकतः 43तमश्लोकपर्यन्तं कथितम् अनन्ताः पूजापद्धतयः सन्ति इति स स्वस्वरूपे नियोजितवान्। ते अद्यावधौ महापुरुषेण संस्थिताः सन्ति। अनेन प्रकारेण श्रीकृष्णस्य स्वकीया स्थितिः गोपनीया तु आसीत्, किन्तु स्वानन्यभक्तं पूर्णाधिकारिणम् अनुरागिणम् अर्जुनं प्रति च प्रकाशितवान्। प्रत्येकं भक्तस्य कृते सम्भवः अयं पन्थाः। महापुरुषाः लक्षाधिकान् जनान् तस्मिन् मार्गे चालयन्ति। निष्कर्षः। अस्य अध्यायस्य आरम्भे योगेश्वरेण श्रीकृष्णेन उक्तं यत् अयं संसारः एकः वृक्षोऽस्ति। पिप्पलसदृशः वृक्षोऽयं। पिप्पलः मात्रैकम् उदाहरणम् अस्ति। उपरि पिप्पलस्य अस्य मूलं परमात्मा विद्यते। नीचैश्च प्रकृतिः पर्यन्तम् अस्य शाखाप्रशाखाः प्रसृताः सन्ति। यः वृक्षमिमं समूलं वेत्ति स वेदज्ञः अस्ति। अस्य संसारवृक्षस्य शाखाः उच्चैः नीचैः च सर्वत्र सन्ति व्याप्ताः। मूलानि अर्थात् तस्य मूलजालमपि नीचैरुपरि च सर्वत्र व्याप्तमस्ति। कुतो हि तन्मूलमेव ईश्वरः अस्ति। स च बीजरूपेण प्रत्येकं जीवहृदये निवसति। पौराणिकम् आख्यानमस्ति यत् एकदा कमलोपरि समासीनः ब्रह्मा विचारितवान् यन्ममोत्पत्तिः कुतः। यतः कमलात् सः प्रादुर्भूतः तस्मिन् कमलनाले प्रवेशं कुर्वन् चलितुमारेभे। अनवरतगत्या चलन्नेवासीत्, किन्तु उद्गमस्थलं स न द्रष्टुं शशाक। तदा हताशो भूत्वा तस्मिन् कमलासने स उपविष्टः। चित्तस्य निरोधक्रियायां बभूव संलग्नः। ध्यानेन च स ब्रह्मा स्वमूलोद्गमं लेभे। परमतत्त्वस्य साक्षात्कारम् अचीकरत् प्रार्थयामास च।
परमस्वरूपतः एव आदेशः मिलितः यत् अहं तु सर्वत्रास्मि, किन्तु मम प्राप्तिस्थानं मात्र हृदयमस्ति। हृदयदेशे यः ध्यायति स मां लभते। ब्रह्मा एकः प्रतीकः अस्ति। योगसाधनायाः परिपक्वावस्थायाम् एव अस्याः स्थितेः जागृतिः भवति। ईश्वरोन्मुखी ब्रह्मविद्यासंयुक्ता बुद्धिः एव ब्रह्मा समुच्यते। कमलं सलिले समधिवसन्नपि निर्मलं निर्लेपं च प्रतिष्ठते। बुद्धिः यावद् इतस्ततः अन्वेषयति तावन्नासादयति। यदा च सैव बुद्धिः निर्मलतायाः आसने समासीना मनसा सहितेन इन्द्रियसमूहं संयोज्य हृदयदेशे निरुणद्धि, तन्निरोधस्य अपि विलीनीकरणस्यावस्थायां स्वहृदयान्तर्गतमेव परमात्मानं प्राप्नोति। अत्रापि योगेश्वर श्रीकृष्णस्य मतानुसारेण संसारः वृक्षोऽस्ति, यस्य मूलं सर्वत्र, शाखापि सर्वत्र वर्तन्ते। कर्मानुबन्धीनि मनुष्यलोके, अर्थात् कर्मणाम् अनुसारेण केवलं मनुष्ययोनौ एव बन्धनं सन्नद्धायते, बध्नाति च। अपराः योनयः तु एतेषां कर्मणाम् अनुसारेण भोगं भुञ्जन्ति। अतः दृढवैराग्यरूपिणा शस्त्रेण अस्य संसाररूपपिप्पलवृक्षस्य त्वं कृन्तनं कुरु। तच्च परमपदम् अन्वेषय, यस्मिन् गताः महर्षयः पुनर्जन्म न प्राप्नुवन्ति। कथं ज्ञायेत् यदयं संसारवृक्षः छेदितः? योगेश्वरः समुदीरयति यत् यः मानमोहाभ्यां सर्वतो विरहितोऽस्ति, यः सङ्गदोषं जितवान्, यस्य कामनाः निवृत्ताः, यश्च द्वन्द्वमुक्तः, सः पुरुषः परमतत्त्वं प्राप्नोति। तत्परमपदं न च सूर्यः, न च चन्द्रमाः, न चाग्निः प्रकाशयितुं पारयति। स स्वयं प्रकाशस्वरूपोऽस्ति। यत्र गत्वा पुनरावृत्य न इह आयाति, तन्मे परमं धाम। यस्य प्राप्तेः अधिकारः समानरूपेण सर्वस्य अस्ति, कुतो हि स जीवात्मा ममैव शुद्धांशः। शरीरस्य त्यागं कुर्वन् सन् जीवात्मा मनसा सहित पञ्चज्ञानेन्द्रियाणां कार्यकलापं नीत्वा नूतनं शरीरं दधाति। संस्कारः सात्विकः अस्ति चेत् तर्हि सात्विकं स्तरं प्राप्नोति। संस्कारः राजसः अस्ति चेत् तर्हि मध्यमं स्थानं। तामसः चेत् संस्कारः तर्हि जघन्ययोनिषु प्रविशति। तथा इन्द्रियाणाम् अधिष्ठातुः मनसः माध्यमेन विषयान् पश्यति, भुनक्ति च। नैतद्दृष्टिपथायते, एतस्य दर्शनस्य दृष्टिः ज्ञानमस्ति। किञ्चित् स्मरणस्य नाम ज्ञानं नास्ति। योगिजनाः हृदये चित्तं समाकृष्य सप्रयत्नं तद्द्रष्टुं शक्नुवन्ति। अतः ज्ञानं साधनगम्यमस्ति। आम्, अध्ययनेन तत्प्रति अभिरुचिः उत्पद्यते। संशययुक्तः अकृतार्थात्मा जनः प्रयत्ने कृतेपि न ते न प्राप्तुमर्हति। अत्र प्राप्तिवतः स्थानस्य चित्रणमस्ति। अतः तस्याः अवस्थायाः विभूतीनां प्रभावः स्वाभाविकः अस्ति। तदुपरि प्रकाशं विकीरन् योगेश्वरः श्रीकृष्णः कथयति यत्
सूर्ये चन्द्रमसि च प्रकाशः अहमस्मि, अग्नौ तेजः अहमस्मि, अहमेव प्रचण्डाग्निरूपे च चतुर्भिः विधिभिः परिपचनीयम् अन्नं पचामि। श्रीकृष्णस्य शब्देषु अन्नमस्ति एकमात्रं ब्रह्म, अर्थात् अन्नं ब्रह्मेति व्यजानात्। यस्याः उपनिषदः श्रीकृष्णः प्रसङ्गम् अमुम् उत्थापितवान् तस्याः निर्णयः अयमेवास्ति, यं प्राप्य आत्मा अयं तृप्तो भवति। वैखरितः परापर्यन्तम् अन्नं पूर्णपरिपक्वं भूत्वा पच्यते, तत्पात्रमपि विलीयते। इदम् अन्नम् अहमेव पाचयामि, अर्थात् सद्गुरुः यावत् सारथ्यं न विदधीत तावत् इयम् उपलब्धिः न भवति। अत उपरि बलं ददानेन योगेश्वरेण श्रीकृष्णेन वावद्यते यत् सर्वेषां प्राणिनाम् अन्तर्देशे स्थितो भूत्वा अहमेव स्मृतिं दापयामि। यत् स्वरूपं विस्मृतम् आसीत् तस्य स्मरणम् अहमेव कारयामि। स्मरणेन सह प्राप्तव्यं ज्ञानम् अपि अहमेवास्मि। तत्र सम्भावितानां बाधानां निराकरणमपि मत्तः भवति। अहमेव वेद्योऽस्मि। विदिते सति च बोधस्यान्तकर्तापि अहमस्मि। कः कं विजानीयात्? अहं वेदविदस्मि। अध्यायस्य आरम्भे कथितमासीत्, यः संसारवृक्षं मूलसहितं जानाति स वेदविदस्ति, किन्तु तस्य छेदकः एव जानाति। अत्र कथयति अहमपि वेदविदस्मि। तेषु वेदवित्सु स्वकीयानामपि गणनां करोति। अतः श्रीकृष्णः अपि अत्र वेदवित् पुरुषोत्तमः अस्ति, यं प्राप्तुम् अधिकारः मानवमात्रस्य अस्ति। अन्ते तेनोक्तं लोके त्रिप्रकारकाः पुरुषाः सन्ति। भूतादिकानां सम्पूर्णं शरीरं क्षरमस्ति। मनसः कूटावस्थायां पुरुषः अयम् अक्षरः, किन्तु अस्ति द्वन्द्वात्मकः। इतोपि परतः यो स परमात्मा परमेश्वरः अव्यक्तः अविनाशी च समुच्यते, सः वस्तुतः अन्यः अस्ति। इयं क्षराक्षराभ्यां परावस्थास्ति, इयमेव परमस्थितिः। इमं सुसङ्गतं कुर्वन् कथयति कृष्णः यत् अहमपि क्षराक्षराभ्यां परतः स एव अस्मि। एतस्मात् जनाः मां पुरुषोत्तमं कथयन्ति। अनेन प्रकारेण उत्तमं पुरुषं ये जानन्ति ते ज्ञानिनः भक्तजनाः सदैव सर्वतो मामेव भजन्ते, तेषाम् अवबोधे नास्ति अन्तरम्। अर्जुन, इदम् अत्यन्तं गोपनीयं रहस्यम् अहं त्वां प्रति कथितवान्। प्राप्तिकर्तारः सर्वेषां पुरतः न कथयन्ति, किन्तु अधिकारी भक्ततः गोपनमपि न विदधाति। गोपनं करिष्यन्ति चेत् तर्हि भक्तः कथं प्राप्स्यति? अस्मिन् अध्याये आत्मनः तिसॄणां स्थितीनां चित्रणं, क्षराक्षरयोः अपि विवेचनं तथा बहूत्तमपुरुषस्य रूपमपि स्पष्टं कृतम्, यथेतः पूर्वस्मिन् कस्मिन् अपि अध्याये न अस्ति। अतः ॐ तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे पुरुषोत्तमयोगो नाम 15 इति श्रीमत्परमहंसपरमानन्दस्य शिष्य स्वामी अडगडानन्दकृते श्रीमद्भगवद्गीतायाः यथार्थगीताभाष्ये पुरुषोत्तमयोगो नाम
पंचदशोऽध्यायः। हरिः ओम् तत्सत्।